अथ 12अधिकशततमः सर्गः। ते रावणवधम् दृष्ट्वा देवगन्धर्वदानवाः जग्मुः स्वैर्विमानैस्ते कथयन्तः शुभाः कथाः। रावणस्य वधम् घोरम् राघवस्य पराक्रमम् सुयुद्धम् वानराणाम् च सुग्रीवस्य च मन्त्रितम् अनुरागम् च वीर्यम् च मारुतेर्लक्ष्मणस्य च पतिव्रता त्वम् सीताया हनूमतिपराक्रमम् कथयन्तो महाभागा जग्मुर्हृष्टा यथा गतम्। राघवस्तु रथम् दिव्यमिन्द्रदत्तम् शिखिप्रभम् अनुज्ञाप्य महाबाहुर्मातलिम् प्रत्यपूजयत्। राघवेणाभ्यनुज्ञातो मातलिः शक्रसारथिः दिव्यम् तम् रथमास्थाय दिवमेवोत्पपातः। तस्मिंस्तु दिवमारूढे सरथे रथिनाम्बरः राघवः परमप्रीतः सुग्रीवम् परिषस्वजे। परिष्वज्य च सुग्रीवम् लक्ष्मणेनाभिवादितः पूज्यमानो हरिगणैराजगामबलालयम्। अथोवाच स काकुत्स्थः समीपपरिवर्तिनम् सौमित्रिम् सत्त्वसम्पन्नम् लक्ष्मणम् दीप्ततेजसम्। विभीषणमिमम् सौम्य लङ्कायामभिषेचय अनुरक्तम् च भक्तम् च तथा पूर्वोपकारिणम्। एष मे परमः कामो यदिमम् रावणानुजम् लङ्कायाम् सौम्य पश्येयमभिषिक्तम् विभीषणम्। एवमुक्तस्तु सौमित्री राघवेण महात्मना तथेत्युक्त्वा सुसंहृष्टः सौवर्णम् घटमाददे। तम् घटम् वानरेन्द्राणाम् हस्ते दत्त्वा मनोजवान् व्यादिदेशमहासत्त्वान् समुद्रसलिलम् तदा अतिशीघ्रम् ततो गत्वा वानरास्ते मनोजवाः आगतास्तु जलम् गृह्य समुद्राद्वानरोत्तमाः। ततस्त्वेकम् घटम् गृह्य संस्थाप्य परमासने घटेन तेन सौमित्रिरभ्यषिञ्चद्विभीषणम्। लङ्कायाम् रक्षसाम् मध्ये राजानम् रामशासनात् विधिना मन्त्रदृष्टेन सुहृद्गणसमावृतम् अभ्यषिञ्चस्तदा सर्वे राक्षसा वानरास्तथा प्रहर्षमतुलम् गत्वा तुष्टुवो राममेव हि। तस्यामात्याज हृशिरे भक्ता ये चास्य राक्षसाः दृष्ट्वाभिषिक्तम् लङ्कायाम् राक्षसेन्द्रम् विभीषणम्। राघवः परमाम् प्रीतिम् जगामसः लक्ष्मणः स तद्राज्यम् महत्प्राप्य रामदत्तम् विभीषणः। सान्त्वयित्वा प्रकृतयस्ततो राममुपागमत् दध्यक्षतान्मोदकांश्च लाजाः सुमनसस्तथा आजह्रुरथसंहृष्टाः पौरास्तस्मै निशाचराः। सतान् गृहीत्वा दुर्धर्षो राघवाय न्यवेदयत् मङ्गल्यम् मङ्गलम् सर्वम् लक्ष्मणाय च वीर्यवान्। कृतकार्यम् समृद्धार्थम् दृष्ट्वा रामो विभीषणम् प्रतिजग्राह तत्सर्वम् तस्यैव प्रतिकाम्यया। ततः शैलोपमम् वीरम् प्राञ्जलिम् प्रणतम् स्थितम् उवाचेदम् वचो रामो हनूमन्तम् प्लवङ्गमम् अनुज्ञाप्य महाराजमिमम् सौम्य विभीषणम्। प्रविश्य नगरीम् लङ्काम् कौशलम् ब्रूहि मैथिलीम् वैदेह्यैमाम् च कुशलम् सुग्रीवम् च सलक्ष्मणम्। आचक्ष्ववदताम् श्रेष्ठ रावणम् च हतम् रणे प्रियमेतदिहाख्याहि वैदेह्यास्त्वम् हरीश्वर। प्रतिगृह्यतु सन्देशमुपावर्तितुमर्हसि। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 12अधिकशततमः सर्गः।